पंचमो अध्यायः। ओम अस्य श्री उत्तरचरितस्य रुद्र ऋषि महासरस्वती देवता अनुष्टुप् छन्दः भीमाशक्तिः भ्रामरी बीजं सूर्यस्तत्त्वं सामवेदः स्वरूपं महासरस्वती प्रीत्यर्थे उत्तरचरित पाठे विनियोगः। ध्यानम्। ॐ घण्टाशूलहलानि शङ्खमुसले चक्रं धनुसायकं हस्ताभयजदधिं घनातिविलसत् शीतासुतुल्यप्रभा गौरी देहसमुद्भवां त्रिजगतां माधारभूता महा पूर्वा मन्त्रसरस्वतीमनुभजे शुम्भादिदैत्यार्दिनी। ॐ क्लीं ऋषिर्वाच पुरा शुभनिषुमभाभ्यामसुराभ्यां सजीवते ते लोक्यं यज्ञाभागश्च हता मदबलास्यात् तावेव सूर्यान्ता तदधिकारं तथेनदं कुबेरमथं याम्यं चक्राक्रेते वरुणश्च च तावेव पवननन्दी च चक्रोतु हरन्ति कर्म च ततो देवा विनिर्धूता कष्टराज्याः पराजिताः हताधिकारास्त्रिदशास्ताभ्यां सर्वे निराकृताः महासुराभ्यां तां देवी समर्त्य पराजिता तयास्माकं वरोदन्तो यथा प्रत्सु स्मृताखिलाः भवतां नाशयिष्यामि तत्क्षणात् परमापदः इति कृत्वा मतिं देवा हिमवन्तं नगेश्वरं जगमुस्तत्र ततो देवी विष्णुमाया प्रतुष्टुवः नमो देवे महादेवे शिवाये सततं नमः नमः प्रकृत्य भद्राये नियताय प्रणतास्मतां रौद्राये नमो नित्याये गौर्ये धान्ये नमो नमः ज्योतिषन्नाये चेन्द्ररूपाण्यै सुखायै सततं नमः कल्याण्यै प्रणतायै वृद्ध्याय सिद्धये कुर्मो नमो नमः हरित्ये भूभृतां लक्ष्म्ये सर्वाण्ये ते नमो नमः दुर्गायै दुर्गपापार्यै सारायै सर्वकारिण्यै ख्यातायै तथैव कृष्णायै धूम्रायै सततं नमः अतिसौम्यातिरुद्रायै नतास्तेयै नमो नमः नमो जगत्प्रतिष्ठायै दैत्याकृते नमो नमः या देवी सर्वभूतेषु विष्णुमायेति संविदिता नमस्तस्ते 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 नमो या देवी सर्वभूतेषु चैतन्याभिधीयते नमस्तस्ते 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 नमो नमः या देवी सर्वभूतेषु बुद्धिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु निद्रारूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु सुधारूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु छायारूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु शक्तिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु तृष्णारूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु शान्तिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु जातिरूपेण संस्थिता नमस्तस्यै नमस्तस्यै
नमस्तस्यै नमो नमः। या देवी सर्वभूतेषु लज्जारूपेण संस्थिता नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु शान्तिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु श्रद्धारूपेण संस्थिता नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु क्रान्तिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु लक्ष्मीरूपेण संस्थिता नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु वृत्तिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु स्मृतिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु दयारूपेण संस्थिता नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु दृष्टरूपेण संस्थिता नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु मातृरूपेण संस्थिता नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु भ्रान्तिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः। इन्द्राणामधिष्ठात्री भूतानां चाखिलेषु या भूतेषु सततं तस्यै याधिदेव्यै नमो नमः। चितिरूपेण या कृत्ये मतेर्व्याव्यं सुता जगत् नमस्तस्यै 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 नमो नमः। स्तुतासुरैः पूर्वं भीष्टसंश्रया तथा सुरेन्द्रदिनेषु सेविता करोतु सा नः शुभहेतुरीश्वरी शुभानि भद्राणि विहन्तु चापदः। या सम्प्रेतं चोदित्यादैत्यापिते रश्माभिराशा च सुरे नमस्यते या च स्मृता तत्क्षणमेव हन्ति नः सर्वपदो भक्तिं विनर्ममूर्तिभिः। ऋषिरुवाच एवं स्वादित्यानां देवानां तत्र पार्वती स्नातुं तो ये जह्न्व्या नृपनन्दन सा वृतान् सूरान् सुवर्दिः सूर्यते तत्र का शरीरकोशतश्चास्या समुद्भूता बविर्शिवा स्तोत्रममेति क्रियते शम्भुदैत्यनिराकृतेः देवेः समतेः समरे निशम्भेन पराजितेः शरीरकोशाध्यस्या पार्वत्या निशताम्बिका कौशिकीति समस्तेषु ततो लोकेषु गीयते तस्या विनिर्गत्यायां तु कृष्णा भूतसापि पार्वती कालिकेति समाख्याता हिमचलकृताश्रमा ततो अम्बिका परं रूपं बिभ्राणां सुमनोहरं ददर्श चण्डो मुण्डश्च हृत्ये शम्भुनिशम्भयो ताभ्यां शुभाय चाख्याता अतीव सुमनोहरा काव्यास्ते स्त्रीमहाराज भाषयन्ति हिमाञ्चलं नैव तादृक् क्वचित् रूपं दृष्टं केनचिद्दूतं याज्ञतां काप्यशो देवी गुहितां चासुरेश्वर स्त्रीरत्नमतिर्चारुणी घोत्यन्ती दिशति श्वासा सा तु तिष्ठन्ति दैत्येन्द्र तां भवान् दृष्टुमर्हति त्रैलोक्ये तु समस्तानि साम्प्रतं भ्रान्ति ते गृहे ऐरावतः समानीतो गजरत्नं पुरन्दरात् परिजातरुश्चायं तथैवोच्चे स्वाहाय विमानं हंसयुक्तमेति तिष्ठन्ति तेङ्गणे रत्नभूतमिहानीतं
यदा सिद्धे सोदुत्तम निधेरस्य महापद्य समानीतो धनेश्वरात् किञ्जलिकिनी ददो चाभित् मार्मलामलापङ्कजां छत्रं ते वारणं गेहे काञ्चनस्त्रावितिष्ठति तथ्यां स्तन्दनौ वरो यः पुरास्थितप्रजापतेः मृत्योरुत्क्रान्तिदा नाम शक्तिरीश्वत्वः हता पाशसलिलराज्यस्य धातुतस्य परिग्रहे निशुम्भ्याभिजातस्य समस्ता रत्नजातयः विहनिरपि तदो तुभ्यमग्नि शोचे च वाशसि एवं दैत्येन्द्ररत्नानि समस्तान्याहतानि ते स्त्रीरत्नमेषा कल्याणी त्वयास्मान् गृहीते ऋषिरुवाच निशप्येति वचो संवः स तदा चण्डमुण्डयोः पेशयामास सुग्रीवं दूतं देव्या महाशुरम् इति चेति च वक्तव्या सा गत्वा वचना मम यथा चाभ्येति सम्प्रीत्या तथा कार्यं त्वया लघु स तत्र गत्वा यत्र सत्रे शैलदेशेति शोभने सा देवी तां ततः प्राह सलक्षणं मधुर्या गिराः दूतवाच देवी दैत्येश्वरः शम्भुस्त्रो लोकेश्वर परमेश्वरः दूतोऽहं प्रेषितस्तेन त्वस्काशमिह गतः अव्याहत्या सर्वासु यः सदा देवयोनिषु नृजेताखिलदैत्यारि स यदा शृणुष्व ततः मम त्रिलोक्यमखिलं मम देवावशृण्वा यज्ञभागाहनं सर्वानुपास्यामि पृथक् पृथक् त्रैलोके वर्तानि मम वैश्यान्यशेषतः तथैव गजरत्नं च हत्वा देवेन्द्रवाहनं क्षीरोदमन्त्रोद्भूतमश्वरत्नं ममामरे उच्चैः सर्वसंसज्ञ तप्रणिप्रत्यसमर्पितं यानि यच्चान्यानि देवेषु गन्धर्वेषु रगेषु च रत्नभूतानि भूतानि तानि मय्येव शोभने स्त्रीरत्नभूतत्वा देवी लोके मह्यः महे वयं सा त्वमस्मानुपागच्छ यतो रत्नभुजो वयं मा वा ममानुजं वापि निशम्भो मरुविक्रमं भस्त्वं पञ्चलापाङ्गी रत्नभूता शिवे यतः परमेश्वर्यमततुल्यं प्राप्यसे मतपरिग्रहात् एतत् बुद्ध्या समालोच्य मतपरिग्रहता व्रजं ऋषिरुवाच इत्युक्ता सा तदा देवी गम्भीरान्तः स्मिता जगो दुर्गा भगवती भद्रा ययेदं ध्यायते जगत् देव्योवाच सत्यमुक्ता त्वया नात्र मिथ्या किञ्चित् त्वयोदितं त्रैलोक्याधिपतिः शम्भो निशम्याश्चापि दारस किं त्वत्र यत् प्रतिज्ञातं मिथ्या तक्ति क्रियते कथं श्रूयतामल्गबुद्धित्वा प्रतिज्ञाया कृता पुरा यो मा जयति संग्रामे यो मे दर्पव्यहोपहति यो मे प्रतिबलो लोके सो मे भरता भविष्यति तथा गच्छतु शम्भोऽत्र निशम्भो वा महाशुरः मा जित्वाङ्की चिरेणात्र प्राणिग्रहातु मे लघु दूतं वाच अवलिप्तासि मेव त्वं देवी ब्रूहि मामृता त्रैलोक्ये कः पुमास्तिष्ठे दग्रे शम्भुनिशम्भयो अन्येषामपि दैत्यानां सर्वे देवनवे युधि तिष्ठन्ति सुमुखे देवी यी पुनः स्त्रीत्वमेकिका इन्द्रध्या सकला देवा तथ्या येषां न संयोगे शुम्भादीनां कथं तेषां स्त्रीपया
तया शशिसम्मुखं सात्वं गच्छामयेवोक्ता पार्श्वोषं मुनिशम्भयो केशाकर्षणनिर्धूत गौरवागागमिष्यसि देवी उवाच एवमेतत् बलिशम्भो निशम्भश्चातिवीर्यवान् किं करोमि प्रतिज्ञा मे यदनालोचिता पुरा सा त्वं गच्छ मो युक्तं ते तदेतत् शरमादृतः तदा चक्षुवासुरेन्द्राय स च युक्तं करोतु तत् इति श्रीमार्कण्डेय पुराणे सावर्णिके मन्वन्तरे देवी महात्म्ये देव्या दूतसंवादो नाम 5मो अध्यायः सम्पूर्णम्।